Ram Sarvebhyah. Welcome to Learning to Chant Sriman Narayanyam, class 65. We shall begin with Dhyana Shlokas. Gurureva gatir gurumeva bhaje, gurunaiva sahasmi namo gurave, na guroh paramam shishurasmi guroho, matirasti gurau mama pahi guro, Shrikanto matulo yasya janani sarvamangala, janakashankaro devaha, tam bande kunjarananam, पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि. Amogha, you can begin with the revision 30. श्रुत्वा पुत्रार्तिखिन्नं खलु भरतमुखात् स्वर्गजातं स्वतातं तप्तो दत्त्वाम्बुतस्मै निदधित भरते पादुकां मेदिनीं च अत्रिन्नत्वाथ गत्वा वनमतिविपुलं दण्डकं चण्डकायम् दैत्यं विराधं सुगतिमकलयश्चारुभोः शारभङ्गी नत्वागस्त्यं समस्ताशरनिकरसपत्राकृतिं तापसेभ्यः प्रत्यश्रौषीः प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदं वीक्ष्य भूजो जटायुं मोदात् गोदातटान्ते परिरमसि पुरा पञ्चवट्यां वधूट्या प्राप्ताया शूर्पणख्या मदनचलधृतेरर्थनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासा दृष्ट्वैनां मृष्टचित्तं खरमभिपतितं दूषणं च त्रिमूर्धम् व्याहिंसीराशरानप्ययुत समधिकांस्तत्क्षणादक्षतोष्मा सोदर्या प्रोक्तवार्ता विवशदशमुखादिष्टमारीचमाजा सारङ्गं सारसाक्ष्या स्पृहितमनुगतः प्रावधीर्बाणघातम् तन्मायाक्रन्दनिर्यापितभवदनुजां रावणस्तामहर्षीत् तेनात्तोऽपि त्वमन्तः किमपि मुदमधास्तद्वधोपाजलाभात् भूयस्तन्वीं विचिन्वन्नहृतदशमुखस्त्वद्वधूं मद्वधेनेत्युक्त्वा याते जटायौ दिवमथ सुहृदः प्रातनोः प्रेतकार्यम् गृह्णानन्तं कबन्धं जघनिथ शबरीं प्रेक्ष्य पम्पातटे त्वं सम्प्राप्तो वातसूनुं भृशमुदितमनाः पाहि वातालयेश. इति श्रीमन्नारायणीये श्रीरामावतारं नाम चतुस्त्रिंशत्तमं दशकं समाप्तं. नारायणाखिलगुरो भगवन्नमस्ते. Prishita, Shloka 1. We can't hear you. Sorry, can you hear me now? Yes. नीतः सुग्रीव मैत्रीं तदनु हनुमता दुन्दुभेः कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयो लुलुविथ युगपत्
पत्रिणा सप्तसालान् हत्वा सुग्रीवघातोद्यतमतुलबलं वालिनं व्याजवृत्त्या वर्षावेलामनैषीर्विरहतरलितस्त्वं मतङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियता व्यूहितां वाहिनीं ताम् ऋक्षाणां वीक्ष्य दिक्षु द्रुतमथ दयिता मार्गणा यावनम्राम् सन्देशं चङ्गुलीयं पवनसुतकरे प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोद्यद्गरुदुरुजव सम्पाति सम्पाति वाक्य प्रोत्तीर्णार्णोधिरन्तर्नगरि जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रक्षुद्योद्यानमक्षक्षपणचणरनः सोढबन्धो दशास्यम् दृष्ट्वा पृष्ट्वा च लङ्कां झटिति स हनुमान् मौलिरत्नं ददौ ते त्वं सुग्रीवाङ्गदादिप्रबलकपिचमूचक्रविक्रान्तभूमि चक्रोभिक्रम्य पारे जलधि निशिचरेन्द्रानुजाश्रीयमानः तत्प्रोक्तां शत्रुवार्तां रहसि निशमयन् प्रार्थनापार्थ्यरोषप्रास्ताग्नेयास्त्रतेजस्त्रसदुदधिगिरा लब्धवान् मध्यमार्गम् Who is Shloka 1? Who was assigned Shloka 1? Unmute yourself or switch on the video. Ramya. Okay. Vashantar Upahrita Girinikaraihi Setumadhapya Yataha Yatunyam Ardya. Sorry, sir, that was wrong split. It is Yatuni Amardya. Repeat. Damshtra Nakhashikari Shila Talashastraihi Svasainyaihi Ramya. Okay, she can't hear. Amogha.
स्वसैन्यैः व्याकुर्वन् तानुजस्त्वम् समरभुवि परं विक्रमम् चक्रजेत्रा वेगात् नागास्त्रबद्धः पतगपति गरुन्मारुतैः मोचितो भूः कीशैः आशान्तर उपाहृत ईशैराशान्तरोपाहृत गिरिनिकरैः सेतुमाधाप्ययातः यातोऽन्यामर्द्य दंष्ट्रा नखशिखरि शिलासालशस्त्रैः दंष्ट्रा नखशिखरि शिलासालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वम् समरभुवि परम् विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपति गरुन्मारुतैः पतगपति गरुन्मारुतैः
पतगपति गरुन्मारुतैः पतगपति गरुन्मारुतैः मोचितो भूः मोचितो भूः कीशैराशान्तरोपाहृत गिरिनिकरैः सेतुमाधाप्ययातः कीशैराशान्तरोपाहृत गिरिनिकरैः सेतुमाधाप्ययातः यातून्यामर्द्य दंष्ट्रानखशिखरिशिलासालशस्त्रैः स्वसैन्यैः यातून्यामर्द्य दंष्ट्रानखशिखरिशिलासालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वम् समरभुवि परम् विक्रमं शक्रजेत्रा व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपति गरुन्मारुतैः मोचितो भूः वेगान्नागास्त्रबद्धः पतगपति गरुन्मारुतैर्मोचितो भूः
मोचितो भूः विक्रमं शक्रेजेत्रा Next shloka, whoever it is. Oh. Next shloka. सौमित्रिः त्वत्र शक्ति प्रहृति गलत असुः वातज आनीतशैल घ्राणात् प्राणानुपेतः व्यकृणुत कुसृति श्लाघिनम् मेघनादम् मायाक्षोभेषु वैभीषण वचनहृतः स्तम्भनः कुम्भकर्णम् सम्प्राप्तम् कंपित उर्वीतलम् अखिलचमो भक्षिणम् यक्षिणोस्त्वम् सौमित्रिस्त्वत्र
सौमित्रिस्त्वत्र सौमित्रिस्त्वत्र शक्ति प्रहृति गलत शक्ति प्रहृति गलत असुर्वात जानीत असुर्वात जानीत शैलघ्राणात् शैलघ्राणात् प्राणानुपेतः व्यकृणुत कुसृतिश्लाघिनम् कुसृतिश्लाघिनम् मेघनादम् मायाक्षोभेषु वैभीषणवचन हृतस्तम्भनः कुम्भकर्णम् वैभीषणवचन हृतस्तम्भनः कुम्भकर्णम् सम्प्राप्तम् कंपितोर्वीतलम् अखिलचमूभक्षिणम् यक्षिणोस्त्वम् सौमित्रिस्त्वत्र शक्ति प्रहृति गलदसुः वातजानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनम् मेघनादम् सौमित्रिस्त्वत्र शक्ति प्रहृति गलदसुर्वातजानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनम् मेघनादम् सौमित्रिस्वस्त्र शक्ति प्रवृत्ति वातजानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृति
कुसृतिश्लाघिनं मेघनादम् कुसृतिश्लाघिनं मेघनादम् सौमित्रि सौमित्रिस्वत्र शक्ति प्रकृति गलदसुर्वात गलदसुर्वात जानीत I don't need it, right? सौमित्रिस्त्वत्र शक्ति प्रहृति गलदसुर्वात जानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादम्. Tell it once. सौमित्रिस्वत्र शक्ति प्रकृति गलद सौमित्रिस्वत्र शक्ति प्रकृति गलद सुवाता वात जानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादम्. मायाक्षोभेषु वैभीषणवचनहृतस्तम्भनः कुम्भकर्णम् मायाक्षोभेषु वैभीषणवचनहृतस्तम्भनः कुम्भकर्णम् मायाक्षोभेषु वैभीषणवचनहृतस्तम्भनः कुम्भकर्णम् मायाक्षोभेषु वैभीषणवचनहृतस्तम्भनः कुम्भकर्णम्. सम्प्राप्तं कंपितोर्वीतलम् सम्प्राप्तं कंपितोर्वीतलम् अखिलचमूभक्षिणम् यक्षिणोस्त्वम् सम्प्राप्तं कंपितोर्वीतलमखिलचमूभक्षिणं यक्षिणोस्त्वम् सम्प्राप्तं कंपितोर्वीतलमखिलचमूभक्षिणं यक्षिणोस्त्वम् सम्प्राप्तं कंपितोर्वीतलमखिलचमूभक्षिणं यक्षिणोस्त्वम्. सौमित्रिस्वत्र शक्ति प्रकृति गलदसुर्वात शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृति श्लाघिनम् कुसृतिश्लाघिनं मेघनादम् मायाक्षोभेषु वैभीषणवचनहृतस्तम्भन कुम्भकर्णं सम्प्राप्तं कंपितोर्वीतलम् अखिलचमूभक्षिणं यक्षिणोस्त्वम्. Good. Next shloka, who is it? जम्भारी
संप्रेषित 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 रथकवचौ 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 रावणेन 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 अभियुध्यन् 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 ब्रह्मास्त्रेण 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 अस्य भिन्दन् अस्य भिन्दन् अस्य भिन्दन् गलततिम् गलततिं गलततिम् अबलाम् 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 अग्निशुद्धाम् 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 प्रगृह्णन् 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 देवश्रेणी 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 वरोज्जीवित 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 समरमृतैः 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 अक्षतैः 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 वृक्षसङ्घैः ऋक्षसङ्घैः ऋक्षसङ्घैः लङ्काभर्त्रा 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 च साकम् च साकं च साकं निजनगरमगाः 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 सप्रियः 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 पुष्पकेण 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 गृह्णन् जम्भारि गृह्णन् जम्भारि गृह्णन् जम्भारि सम्प्रेषितरथकवचौ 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 रावणेनाभियुध्यन् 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 ब्रह्मास्त्रेणास्य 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 भिन्दन् गलततिम् भिन्दन् गलततिं भिन्दन् गलततिम् अबलामग्निशुद्धाम् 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 प्रगृह्णन् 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 देवश्रेणीवर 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 उज्जीवितसमर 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 मृतैरक्षतैः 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 ऋक्षसङ्घैः ऋक्षसङ्घैः ऋक्षसङ्घैः
ऋक्षसङ्घैः लङ्काभर्त्रा च साकम् लङ्काभर्त्रा च साकं लङ्काभर्त्रा च साकं निजनगरमगाः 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 सप्रियः पुष्पकेण सप्रियः पुष्पकेण सप्रियः पुष्पकेण गृह्णन् जम्भारि सम्प्रेषित I am not able to hear you. Is everyone able to hear you? I can see you telling, but I can't hear you. Is it the same for everyone? Yes. Now I can. गृह्णन् जम्भा सम्प्रेषित Jambhari. गृह्णन् जम्भारि सम्प्रेषित गृह्णन् जम्भारि सम्प्रेषित रथकवचौ रथकवचौ रावणेनाभियुध्यन् रावणेनाभियुध्यन् गृह्णन् जम्भारि सम्प्रेषित रथकवचौ रावणेनाभियुध्यन् गृह्णन् जम्भारि सम्प्रेषित रथकवचौ रावणेनाभियुध्यन् गृह्णन् जम्भारि सम्प्रेषित रथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलाम् अग्निशुद्धां प्रगृह्णन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलाम् अग्निशुद्धां प्रगृह्णन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निशुद्धां प्रगृह्णन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निशुद्धां प्रगृह्णन् देवश्रेणीवरोज्जीवित समरमृतैः अक्षतैर्ऋक्षसङ्घैः देवश्रेणीवरोज्जीवित समरमृतैरक्षतैर्ऋक्षसङ्घैः मृतैरक्षतैर्ऋक्षसङ्घैः देवश्रेणीवरोज्जीवित
समरमृतैरक्षतैर्ऋक्षसङ्घैः देवश्रेणीवरोज्जीवित समरमृतैरक्षतैर्ऋक्षसङ्घैः देवश्रेणीवरोज्जीवितसमरमृतैरक्षतैर्ऋक्षसङ्घैः समरमृतैरक्षतैर्ऋक्षसङ्घैः लङ्काभर्त्रा च साकम् लङ्काभर्त्रा च साकम् निजनगरमगाः निजनगरमगाः सप्रियः पुष्पकेण सप्रियः पुष्पकेण लङ्काभर्त्रा च साकम् निजनगरमगाः सप्रियः पुष्पकेण लङ्काभर्त्रा च साकं लङ्काभर्त्रा च साकं निजनगरमगाः निजनगरमगाः सप्रियः पुष्पकेण लङ्काभर्त्रा च साकं निजनगरमगाः सप्रियः पुष्पकेण full now गृह्णन् जम्भारि सम्प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निशुद्धां प्रगृह्णन् देवश्रेणीवरोज्जीवितसमरमृतैरक्षतैर्ऋक्षसङ्घैः लङ्काभर्त्रा च साकं निजनगरमगाः सप्रियः पुष्पकेण good. Now these are not very easy to tell shlokas, they're very nice to tell shlokas. Once you memorize or get very comfortable with them, they'll be very nice to recite. Next shloka. Amogha, only one more shloka for today. Either Amogha or Hrishita. Whoever wants to tell can tell. One of you switch on. प्रीतः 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 दिव्याभिषेकैः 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 अयुतसमधिकान् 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 वत्सरान् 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 पर्यरंसीः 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 I think there's a visarga missing there. It's not Paryaramsi, it is Paryaramsihi. Visarga is there. Yeah. Addressing to Guru Vayu. Maithilyam. मैथिल्यां मैथिल्यां Papavacha. पापवाचा पापवाचा Shiva Shiva Kilatam. शिव शिव किलतां शिव शिव किलतां Garbhineem. गर्भिणीं गर्भिणीं Abhyahasihi. अभ्यहासीः अभ्यहासीः Shatrughnena. शत्रुघ्नेन शत्रुघ्नेन Ardayitva. अर्दयित्वा अर्दयित्वा Davana Nishicharam.
लवणनिशिचरं लवणनिशिचरं प्रार्दयः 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 शूद्रपाशम् शूद्रपाशं शूद्रपाशं तावत् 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 वाल्मीकिगेः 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 कृतवसतिः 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 उपासूत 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 सीतासुतौ ते सीतासुतौ ते सीतासुतौ ते प्रीतो दिव्याभिषेकैः प्रीतो दिव्याभिषेकैः प्रीतो दिव्याभिषेकैः अयुतसमधिकान् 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 वत्सरान् पर्यरंसीः वत्सरान् पर्यरंसीः वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा मैथिल्यां पापवाचा मैथिल्यां पापवाचा शिव शिव किल ताम् शिव शिव किल तां शिव शिव किल तां गर्भिणीमभ्यहासीः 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 शत्रुघ्नेनार्दयित्वा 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 लवणनिशिचरम् लवणनिशिचरं लवणनिशिचरम् प्रार्दयः शूद्रपाशम् प्रार्दयः शूद्रपाशं प्रार्दयः शूद्रपाशम् तावद्वाल्मीकिगेः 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 कृतवसतिरुपासूत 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 सीतासुतौ ते सीतासुतौ ते सीतासुतौ ते प्रीतो दिव्याभिषेकैरयुत प्रीतो दिव्याभिषेकैरयुत प्रीतो दिव्याभिषेकैरयुत समधिकान् वत्सरान् पर्यरंसीः समधिकान् वत्सरान् पर्यरंसीः समधिकान् वत्सरान् पर्यरंसीः प्रीतो दिव्याभिषेकैरयुत समधिकान् वत्सरान् पर्यरंसीः प्रीतो दिव्याभिषेकैरयुत समधिकान् वत्सरान् पर्यरंसीः प्रीतो दिव्याभिषेकैरयुत समधिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव मैथिल्यां पापवाचा शिव शिव मैथिल्यां पापवाचा शिव शिव इलतां गर्भिणीमभ्यहासीः किल तां गर्भिणीमभ्यहासीः किल तां गर्भिणीमभ्यहासीः
मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्दयः शूद्रपाशम् लवणनिशिचरं प्रार्दयः शूद्रपाशम् लवणनिशिचरं प्रार्दयः शूद्रपाशम् शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्दयः शूद्रपाशम् शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्दयः शूद्रपाशम् शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्दयः शूद्रपाशम् तावद्वाल्मीकिगेः कृतवसतिः तावद्वाल्मीकिगेः कृतवसतिः तावद्वाल्मीकिगेः कृतवसतिः उपासूत सीतासुतौ ते उपासूत सीतासुतौ ते उपासूत सीतासुतौ ते तावद्वाल्मीकिगेः कृतवसतिरुपासूत सीतासुतौ ते तावद्वाल्मीकिगेः कृतवसतिरुपासूत सीतासुतौ ते तावद्वाल्मीकिगेः कृतवसतिरुपासूत सीतासुतौ ते प्रीतो दिव्याभिषेकैरयुतसपथिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्दयः शूद्रपाशम् तावद्वाल्मीकिगेः कृतवसतिरुपासूत सीतासुतौ ते Okay, good. I thought of taking 2 more lines. It's okay. We will stop here. I will repeat these 4 shlokas. Then we will take some questions. I will repeat for these 4 from 5 to 8. कीशैराशान्तरोपाहृतगिरिनिकरैः सेतुमाधाप्ययातः यातोऽन्यामर्द्यदंष्ट्रा नखशिखरिशिलासालशस्त्रैः स्वसैन्यैः व्याकुर्वन् सानुजस्त्वं समरभुवि परं विक्रमं शक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपतिगरुन्मारुतैर्मोचितो भूः सौमित्रिस्त्वत्र शक्तिप्रहृतिगलदसुर्वातजानीत शैलघ्राणात् प्राणानुपेतो व्यकृणुत कुसृतिश्लाघिनं मेघनादम् मायाक्षोभेषु वैभीषणवचनहृतस्तम्भनः कुम्भकर्णम् सम्प्राप्तं कम्पितोर्वीतलमखिलचमो भक्षिणं व्यक्षिणोस्त्वम् गृह्णन् जम्भारि सम्प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गलततिमबलामग्निशुद्धां प्रगृह्णन्
देवश्रेणीवरोज्जीवितसमरमृतैरक्षतैर्क्षसङ्घैः लङ्काभर्त्रा च सा कन्निजनगरमगाः सप्रियः पुष्पकेण प्रीतो दिव्याभिषेकैरयुतसमधिकान् वत्सरान् पर्यरंसीः मैथिल्यां पापवाचा शिव शिव किल तां गर्भिणीमभ्यहासीः शत्रुघ्नेनार्दयित्वा लवणनिशिचरं प्रार्थयः शूद्रपाशम् तावद् वाल्मीकिगेः कृतवसतिरुपासूत सीतासुतौ ते. Two more shlokas in Ramayana. Any questions? You can raise your hands. We will not have student recitation today also. We shall see next week sometime. Many of you have improved in student recitation, so no issues with that. Venkateshwara Gopala, then Kalyani Rajagopala. This Chanda's name, 19 letters per quarter. Can you repeat? The 19 letters per quarter is Shardula Vikredita. 21 letters per quarter? Sragdhara. Shakvara. Sragdhara. Sragparak. Okay. Dhanyavad. Here you can see. This is on the slide. Kalyani Rajagopalan. Sragdhara. Sragdhara. Kalyani Rajagopalan, you can unmute yourself. Yourself muted. Then Chitra Tyagarajan. Kalyani Rajagopalan. Yes. Namaskaram. Namaskar. First of all, hearty congratulations to both of you for a happy married life. Thank you. Thank you. Then I have one doubt. In Dasakam 35, verse number 2, second line, is it Rikshanam or Rukshanam? It is neither. It is neither Ru. It is neither Ru nor Ri. It is R. It is a Swara Akshara. The pronunciation, yeah. You listen to the recording. There is a difference between Ru, Ri, and R. That's why you see in English it is an R with a dot below. It is not RU or RI. Okay. For Rishi, for Rinam, all that is the same. This Rikara is a Swarakshara. It has a little Repa, but it is Swarakshara, so there is no Ru or Ri or anything. It is R. Oh. Can I tell that? Can you please correct me? Sugrivenanujokya sabayam abhiyata vyuhitam vahinim tam rikshanam vikshya It is right. dikshu. It's very close. It is close to very good. Rikshana. Actually, I am attending very few classes only through webinar, and regularly I am learning from YouTube. Due to some personal constraints, I am not able to attend during 8 to 9, though I have registered from the beginning. And I'm not able to access the Patam from the your website. The shloka, I'm not able to access. That shouldn't be a problem. If you sometimes you just log out of the website. That is why you're not able to access. You just log in, it should work. If not, you send a mail to Vyoma support. I am not sure why. Okay. And one more thing. So far, I have not been. I have not attended properly. So I have not asked for a chance to recite. At least in the next class, I want to recite to you personally. In the class, I want to recite after class. That is after class. When there are student recitations, you can recite. When I say students can recite. Should I raise hand for that? Yes. Today I will not be having, but some weeks, every alternate week or some, I have it. Many times I have it. That time you can raise your hand. Today the recitation is not there. Okay. Today it is not. Okay. Thank you, Ji. Thank you, Ji. Dhanyavad. Dhanyavad. Ram Ram. Chitra Tyagarajan. Chitra Tyagarajan. Then Kalpana Rajagopal. Chitra Tyagarajan, you were unmuted, then you muted. I'm not able to hear you. Maybe you're speaking, but I'm not able to hear you. You're unmuted. I can see that.
I'm not able to hear you. Kalpana Rajagopal, you can speak. Kalpana Rajagopal, you can unmute yourself. Chitra Sumant. 3 of you, but I'm not able to hear any of you. Hopefully the problem is not on my side. Any of you may begin speaking. Chitra Tyagarajan, Kalpana Rajagopal, or Chitra Sumant. I have unmuted all 3 of you. Is the problem on my end? Okay, wait. Panchadana Swaminathan sir. Mahodaya. Hello, can you hear me? Hello? I can hear you. I can hear you. The meter Sraddhara, the way Moga recited, he had put in some musical connotation to it. Is there a one-to-one relation between the meters, which is 34 aksharas, 17 aksharas, with their music? No. Directly to musical. Each one can be put in any raga musical. I've seen that in the Narayaniam, which they have sung 100 dashakams in 100 ragas. Though the meter repeats, Sraddha repeats in multiple places, but each one they have put a different raga. So at least to raga, there is no one-to-one connection. Even to tala, based upon how you pull in the raga, you might be able to change the tala. But since the aksharas are fixed, you might be able to put. I have not done anything. I have not done such analysis, but you might be able to fit it to a particular tala better than others. Yeah, tala and raga. Tala goes very well with the chantas. That will happen. That meter will be there. Yes. Yeah, especially as you said, these meters look complicated when you learn. Once you get figure out, it's really beautiful. Really, then it becomes beautiful. First it is difficult, then it is beautiful. Yeah, it's much better than Vasanta Talaka. It's easy to recite it, but this is much more beautiful. Really. Dhanyavadaha. Chitra, Sumant, or Tyagarajan, any of you might speak if I am able to hear. I'm sorry, I think there was a mistake there. I don't have any questions. I think I muted, then you muted, something happened. Yes. I don't have any questions though. It's just by mistake. Okay, no problem. No issues. Padmaja Ananta Iyer. Padmaja Ananta Iyer or Kalpana Rajagopal. Namaskaram Guruji. Kalpana Rajagopal. Yes. Then Shloka number 7, I have a doubt. Dashakam 35. Yes. This Akshatai Ruksha Sanghaihi or third line, sorry, 7th Shloka, third line. Is that Akshatai Ruksha Sanghaihi or Riksha Sanghaihi? How to pronounce it? That Rikara is same, just like the previous person asked. Like that we had there also. Same Riksha. There it was Rikshana, here it is Riksha Sangha. So there is Akshatai, which is Rakara, then Rikara. Akshatai Riksha Sanghaihi. That you should just hear again and again. Multiple times you hear that, you will get the difference. Yeah. Okay. Thank you very much. Thanks. Thank you. Ram. Padmaja Anantayya. Ram. In the same line, the first line, Grihnan or Grinhan? Grinhan. The Nakara first and Hakara later. Okay. Grinhan. Okay. Thank you. Ram. I think that is the end of questions. Chitra Tyagarajan, I am not able to hear. That is okay. Ram Sarvebhyaha. Shubhamastu. Shubharatrihi. Agrima Saptahante Drakshyaಮ.